ॐ श्रीगुरुभ्यो नमः। अथ वैनायकत्रिशती। ॐ गणेश्वरो गणक्रीडो गणनाथो गणाधिपः गजाननो गणपतिर्नित्यानित्ये निरामयः निर्मलो निष्कलो नित्यो नादमध्ये प्रतिष्ठितः निधिर्निधिप्रियपतिर्नादातीतो निधिप्रदः नदीनतभुजो नाथ जनको विघ्ननायकः विनायको विरूपाक्षो वरदो विश्वपालकः विघ्नकृत् विघ्नशरणो गजदन्तो गजध्वनिः गणराजो गणश्रीदो गणपूज्यो गणेष्टदः नागाननो निम्ननाभिर्नित्यानन्दो निरङ्कुशः नलिनीकामुखो नित्यम् नित्यानित्यावदस्थितः पूर्णानन्दः परम् धाम परमात्मा परात्परः परम् पदम् पशुपतिस्तत्त्वम् पदनिरूपितः तत्त्वानाम् परमम् तत्त्वम् तारकस्तारकान्तकः तारकान्तरसंस्थानस्तारकान्तकपूर्वजः हिरण्मयपुरान्तस्थो हृदयालाननिश्चलः हृत्पद्मकर्णिकाच्छायः अर्गकेलो सरोवरः हेरम्बो हवनो हव्यो विधाता विश्वतोमुखः विकर्ता विश्वतश्चक्षुर्वन्द्या वेदान्तगोचरः मदोत्कटो मयूरेशो मोहिनीशो महाबलः महागणपतिर्मेघनाथो हृत्पद्मसंस्थितः कर्मसाक्षिर्कर्मकर्ता कल्पः कर्मात्र पूजितः वक्रतुण्डो विघ्नराजो विद्यातो विजयस्थिरः विश्वकर्ता विश्वमुखो कामदाता कटङ्कटः कल्पकः कुमारगुरुः किरीटी कुलपालनः वैमुख्यहतदैत्यश्रीर्वराहरतनो वशी वागीश्वरी पतिर्वाचा सिद्धो वायुसुकीलकः नन्दिप्रियो नगसुतानन्दनो निजसंस्थितः नष्टद्रव्यप्रदो नाथो नारायणसुपूजितः उच्छिष्टगणवुच्छिष्टः उच्छिष्टगणनायकः उपेन्द्र उडुबृन्मालिरुदारस्त्रीदशाघ्रणीः पद्मप्रसन्ननयनः प्रणताज्ञानमोचनः प्रत्यूहाज्ञानविज्ञानः प्रत्यूहहिमहव्यभुक् प्रत्यूहाम्बोधिकालाग्निः प्रत्यूहकरलामृतः मृत्युञ्जयो मुक्तिदाता महानाथो मदोत्कटः मदनावत्याश्रिताङ्घ्रिर्मुद्गरायुधधारकः शर्घलः शम्भुतनयः शक्तिजः शम्भुजास्य भूः शिवासुखावहः शम्भुः तेजो भूः शम्भुकोपः वाणी जिह्वो व्योमनाभिः वाग्मी वासवनासिका वैनायकसहचरो विधृतालिसमूहकः स्तवस्तुतिपरस्तव्यस्तुतितुष्टस्तुतिप्रियः महालक्ष्मीप्रियतमो मातुलिङ्गधरो महान् मदनावत्याश्रिताङ्घ्रिरः बुद्धिर्मनोहरः
मोहिनी मोहनो ज्येष्ठो ज्येष्ठराजो जगन्मयः ज्येष्ठपूजितो ज्येष्ठेशो ज्येष्ठराजपते स्थितः षडक्षरः षडाधारः षट्चक्रो परिसंस्थितः षडृतुकुसुमस्रग्वरः षण्मुखः षण्मुखाग्रजः रौद्रीमुद्रितपादाब्जोरिष्टसिद्धिप्रसादनः रुद्रप्रियो रुद्रपत्नीपुत्रो रुद्रशिरोधरः रत्नमण्टपमध्यस्थो जपपूजनतोषितः जप्यो जपो जपपरो जिह्वासिंहासनप्रभुः जितेन्द्रियेष्टसन्धाता ब्रह्मेशो ब्रह्मणस्पतिः ब्रह्माण्डकुम्भो ब्रह्मस्तो ब्रह्मचारी बृहस्पतिः हंसो वरो हस्तिपतिः हर्षदो हव्यकव्यभुक् हातिविद्याशक्तिपतिर्हृल्लेखामन्त्रमध्यकः नामपारायणप्रीतो नामनिष्ठवरप्रदः नामदार्चनसन्तुष्टो नागेन्द्रतनयो नटः निजानन्दः सन्निषण्णो बालकेलिकुतूहली ब्रह्ममूर्धा ब्रह्ममुखो ब्रह्माण्डावलिमेखला बृहदारण्यसंवेद्यो ब्रह्मणाम् ब्रह्मणस्पतिः मयूरनायको मायापतिर्मूषिकवाहनः मन्दारपूजनप्रीतो मन्दारकुसुमप्रियः मन्दारमूलसञ्जातो नागभूषणभूषितः नागहारकटीसूत्रो नागयज्ञोपवीतवान् नागराजयोगदाता नागकन्यासु शान्तिदः नारायणार्चितपदो संयोगानन्दविग्रहः सृष्टिस्थितिलयक्रीडः सर्वभेषजभेषजम् सिन्धूरितमहाकुम्भः सामगानरथः सुखी तत्पदस्तत्पदाराध्यस्तत्पदार्थस्वरूपवान् तत्त्वमस्याकृतितरस्तत्त्वमस्यर्थविग्रहः तत्त्वमस्यर्थसंवेद्यो ह्यानन्दमूर्तिदारकः आधारपीठ आमोद आश्रिताभीष्टदायकः आदिमध्यान्तरहितः आकुराजमहारथः निजभक्तप्रियतमो नरनारायणार्चितः नारायणः श्रीपूर्वाङ्गो नटराजसुपूजितः निरालम्बयोगगम्यो निदिध्यासवरप्रियः श्रीङ्कारशक्तिसंयुक्तः श्रीपतिर्श्रीनिकेतनः श्रीङ्कारविग्रहः श्रीदः सिद्धिबुद्धिविनायकः विराट् विश्वो वेदपतिर्वेदकर्ता विराट्सुतः विराट्पतिरूर्ध्वलोकगतरूर्ध्वविनायकः ऊर्जस्वान् ऊष्मलमतः ऊहा भोगदुरासदः ऊनषोडशवर्षाढ्यस्तिर्यग्गतिविनाशकः तिथिमात्रसुसम्पूज्यस्तिथिमात्रवरप्रदः तत्त्वेष्टदस्तत्त्वपतिस्तत्त्वा तत्त्वविवेकदः भीमरूपो भूतपतिर्भूपतिर्भुवनेश्वरः भ्रूक्षेपमध्यचक्षुषो भूतिदः सोमभूषणः स्वतन्त्रः सत्यसङ्कल्पः सत्यसङ्कल्पदायकः स्वसंवेद्यश्च सर्वज्ञो दण्डभृद्दण्डनायकः दक्षयज्ञप्रमथनो दयावान् दैत्यमोहनः
दिव्यवैभवसन्धाता सुरकुञ्जरभेदनः साक्षी समुद्रमथनः सदसद्व्यक्तिदायकः स्वसंवेद्या सम्प्रज्ञात योगगम्यः स्वदक्षिणः दन्तप्रभिन्नाभ्रमालो दैवार्थनृगजाकृतिः दंष्ट्रालग्नद्वीपघटो दैत्यवारणधारण दुरासतगर्वहरो दिवो दासवरप्रदः नेति कर्ता नेति पदो नेति ब्रह्मवरप्रदः नेति स्वानन्दपदतो नेति शक्तिसमन्वितः नेत्यसम्प्रज्ञातमय योगलभ्यसुविग्रहः ओङ्कारशक्तिसहितः ओङ्कारमुखराजितः ओङ्कारवाच्य ओङ्कार ओङ्कारपूर्णविग्रहः ओङ्कारमय विश्वात्मा गङ्कारमन्त्रविग्रहः गङ्कारजपसन्तुष्टो गङ्कारभूमरूपवान् गङ्कारो गम्मन्त्रवेद्यो गम्ब्रह्मस्थितिदायकः इदं वैनायकं नाम्नां त्रिशतीं यः पठेन्नरः धनधान्यपशून् पुत्रान् रूपं विद्यान् बलं श्रियम् आरोग्यं धर्ममर्थं च कामं मोक्षमवाप्नुयात् आयुष्यवर्धनं तस्य भवेत् सिद्धिनिरन्तरम् इति श्रीवैनायकत्रिशतीं सम्पूर्णम्।